श्री कृष्ण लीला तरंगम योजयित्वा कूचिपुड़ी नृत्यम निर्माणं कृतवान्। अतः सद्यः यदा कदापि वयं कूचिपुड़ी नृत्यं पश्यामः तदा तरंगम अपि गायन्ति। नारायणतीर्थस्य जननं कदा आसीत् इति स्पष्टतया कोऽपि न जानाति, परन्तु अष्टादशशताब्दः इति सर्वे चिन्तयन्ति। अतः यत्कोऽपि अपि विकिपीडिया वा कुत्रापि पुस्तकेषु अपि सन्ति, तत्र अष्टादश इति इत्यादि सप्तादश वा। सः मध्वः, अतः कृष्णभक्तिभावं प्रदर्शनं कर्तुं कुत्रापि कलाकारम् इति तस्मिन्नेव प्रदर्शनेषु अपि कृष्णभक्ति इति रूपेण किमपि नृत्यं वा सङ्गीतं रूपेण वा किमपि करोति। अतः कृष्णभक्तिभावं प्रचारं कर्तुम् उत्सुकः आसीत्। श्रीकृष्णलीला इति सत्येन्द्रयोगी, तस्य नाम इति तस्य शिष्यः, कृष्णभक्तिभावं प्रचारं तत्र कृष्णलीला तरङ्गमिति रूपेण इति गीतानि अपि कृतवान्। सा श्रीकृष्णलीलाः उपयोगं कृत्वा गीतानि निर्मितवान्। तस्मिन् पुस्तके एव एकशतं पञ्चाशत् गीतानि सन्ति चत्वारिंशत् भिन्नरागेषु। अतः सङ्गीतकलाकारः अपि आसीत्, यतः तत् ज्ञानं प्रायशः तस्मिन् उन्नतस्तरः आसीत्। नारायणतीर्थस्य जननं अद्यतन आन्ध्रप्रदेशे आसीत्। अतः यद्यपि तरङ्गानि संस्कृतेन सन्ति, तथापि आन्ध्रप्रदेशे एतानि गीतानि कूचिपुरी नृत्यं प्रदर्शनानि च प्रसिद्धानि। नारायणतीर्थस्य परम्परे त्यागराजः अपि आसीत् गच्छतकालेन, तत्र प्रायशः तस्मिन् स्तरे तस्य शिष्य इति त्यागराजः। अतः किञ्चित् समयः अनन्तरं यत् शतवर्षेभ्यः अनन्तरं नारायणतीर्थस्य परम्परे त्यागराज तत्र तेलुगुभाषायां सः गीतं निर्मितवान्। परन्तु त्यागराजः तेलुगुभाषया निर्मितवान्, परन्तु तत्र तस्मिन् अष्टादशशताब्दः तस्मिन् समये नारायणतीर्थं सम्पूर्णं संस्कृतेन अपि लिखितवान्। यतः अहं चिन्तयामि प्रायशः संस्कृतं तस्मिन् समये अपि अधिका भाषा उपयोगं कृतवन्तः इति प्रायशः तस्मिन् तत् सरलं सरलसंस्कृतेन वा किमपि सर्वे प्रायशः जानन्ति, अतः सामान्यतः गीतानि अपि संस्कृतेन लिखितवन्तः स्युः। तरङ्गस्य कूचिपुरी नृत्यस्य सम्बन्धः कथम् उत्पन्नः इति नारायणतीर्थस्य शिष्यः सित्येन्द्रयोगी, तस्य नृत्यकलाकार इति निपुणः आसीत्। सित्येन्द्रयोगी कूचिपुरी नृत्यं प्रचारं कृतवान्। तत्र कूचिपुरी नृत्यं भरतनाट्यनृत्यम् अपि तस्य ज्ञानम् अधिकम् आसीत्। अतः तस्य गुरोः गीतानि उपयोगं कृतवान्, तत्र प्रचारं कर्तुम् उत्सुकः आसीत्। यद्यपि कूचिपुडी नृत्यं पुरातनम् अस्ति, तथापि तस्मिन् तरङ्गम् उपयोगं सित्येन्द्रयोगी अष्टादशशतेभ्यः मध्ये एव कृतवान्। कूचिपुडी नृत्यं भरतनाट्यम् इव नाट्यशास्त्र इति किञ्चित् भिन्नरूपेण अस्ति। इत्युक्ते क्रिस्पूर्वं द्विशत समये द्विशतशताब्दः इति सित्येन्द्रयोगी कूचिपुडि इति नाम्ना ग्रामतः, अतः तत्र उपयोगं कृत्वा तत्र नृत्यम् इति प्रसिद्धः इति विषयः सर्वे जानन्ति। अतः तत् उपयोगं कृत्वा तरङ्गम् इति उपयोगं कृत्वा आन्ध्रप्रदेशे कूचिपुडि ग्रामः अस्ति। एषः ग्रामः विजयवाडासमीपे अपि इदानीमपि अस्ति, तत्रापि कूचिपुडिनृत्यम् उपयोगं शास्त्रमपि पाठशाला अपि सन्ति। अतः प्रायः नृत्यस्य विषयस्य रुचिः आसीत् तत्र। तस्मिन् प्रसिद्धं नृत्यप्रदर्शनं भामाकलापम् इति नृत्यम् इति प्रसिद्धं, यतः कृष्णभक्तिमध्ये सत्यभामायाः भक्तिः इति अपि प्रसिद्धमार्गः अस्ति, भक्तिमार्गः अस्ति। तत् उपयोगं कृत्वा भामाकलापमिति प्रदर्शनं कृतवान्।
तस्य प्रामुख्यं किमर्थम् अस्ति इत्युक्ते कृष्णभक्तिभावः मध्ये प्रसिद्धः मार्गः इति भक्तिभावः इत्युक्ते किमपि भामा सत्यभामायाः वा रुक्मिणी देव्याः एव वा किमपि भावना योजना स्वीकृत्य तस्य उपयोगं कृत्वा कृष्णभक्ति अस्ति यतः तस्मिन् तदा श्रीकृष्णस्य पत्नी सत्यभामायाः कीदृशी भक्तिभावरूपेण अस्ति इति वर्णनम् अस्ति अस्मासु अपि तादृशी भक्तिः भवेत् इति सूचना तत् उपयोगं कृत्वा तस्मिन् विषये वेम्पटिचिन्नसत्यमिति प्रसिद्धः कलाकारः इदानीं सः नास्ति परन्तु तस्य शिष्याः अनेकाः सन्ति आ विश्वे एव इदानीं पुष्पनृत्यं प्रसिद्धः तस्य कारणात् तथा नारायणतीर्थस्य कृष्णतरङ्गिण्याः गीतानि उपयोगं कृत्वा सिद्धेन्द्रयोगी कूचिपूरिनृत्यस्य नूतनं प्रदर्शनं निर्मितवान् सद्यः सर्वत्र कूचिपूरिनृत्यं जानन्ति यतः श्रीवेङ्कटचिन्नसत्यं महोदय कृतवान् कारितवान् अस्ति तस्य शिष्याः अनेकाः इदानीम् उक्तवती यत् आविश्वे अभारतीयाः अपि कूचिपूरिनृत्यं जानन्ति अपि च गिनस् बुक् पुस्तकं मध्ये अपि एकदा सान् होसे सिलिकान् आन्ध्रा इति नाम्ना कोऽपि गणः अस्ति ते अपि भारतं गत्वा तत्र अधिकाः जनाः एकवारम् एकदा मिलित्वा कुच्पूरिनृत्यं कृतवन्तः तत्र गिनस् पुस्तके अपि अस्ति इदानीम् अतः प्रदर्शनमपि तत्र प्रसिद्धः तादृशप्रसिद्धस्तरः अभवत् इदानीं वयं किञ्चित् गीतम् अतः भिन्न द्वयोः अपि मिलित्वा अपि करिष्यन्ति यत् सिद्धेन्द्रयोगी अपि नृत्यं निर्माणं कृतवान् तदपि नारायणतीर्थस्य तरङ्गम् उपयोगं कृतवान् तत्र एकं भिन्नरूपेण कूचिपूडि प्रदर्शनं तत् कूचिपूडि अपि भरतनाट्यम् एव वेदेषु अपि तस्मिन् समये एव नाट्यशास्त्रमध्ये आसीत् तद् नूतनप्रदर्शनम् इति रूपेण कृतवान् तत् वयं किञ्चित् पश्यामः प्रथमतया वयं शृणुमः Click on their picture and then click right on it. Bring them up to their face. There's no hand. वसुदेव करणे सी
Nitya Miyojitvata Syaya Kipanasthi. Prasita, please talika, yaha, umri, nitya Miyojitvata Syaya Kipanasthi.